अतश्री लक्ष्मी सहस्रे सौन्दर्यस्तबकः अष्टमः वन्दे सौन्दर्यपर्याप्ति भूमिं कामपि देवताम् अब्जं सहोदरं यस्याः शंसं त्यज्यशरं सुतम् वन्दे सौन्दर्यपर्याप्ति भूमिं कामपि देवताम् अब्जं सहोदरं यस्याः शंसं त्यज्यशरं सुतम् अद्वैतमक्षिभिरिह श्रवसां यदि स्याति द्वैतं पृथक् यदि पुनारसनातु रसनातु च स्याति ईशीय वर्णयितुम् अन्नवराजकन्ये तत्तादृशं किल तव अभयवाभिरूप्यम् मौनौ त्वयादि विधृता मधुपौघवैत्रीम् चित्रं करोति कमले हिकुरप्रपञ्चः माने कृतेऽपि भजते मलिनैकसख्यम् प्रायेण देवि कुटिलप्रकृतेः स्वभावः न त्वं दधासि नवचम्पक बाल्यमम्ब कर्तुं निसर्गसुरभौ कबरे सुगन्धम् न त्वं दधासि नवचम्पकमाल्यवम्ब कर्तुं निसर्गसुरभौ कबरे सुगन्धम् किं तर्हि कुन्तल परिमल सारलाभ लोभभ्रम भ्रमरलोक निवारणाय ऋचं रचयितुं कचे रुचिर पुष्पवर्गैः सदम् सदा दहसि भूषणम् सहसुधरं शुना कूषणम् उभामभवतामतो जननि पुष्पवन्ताविमौ तयोर्घटनयोत्तमः श्रियमुपैषि तत्रार्थिकीम् सुमनोवर वासवासना जुषिता कृष्ण घना
शक्तिशालिनः वरदे विजयन्ति कुन्तलाः भवदीया सकलापभृज्जयाः जलभृतिभाजि सिन्धुवन्ये शिखिषु द्वेषम् उपेयुषि परमम् तमसा कलिते तवोपपन्नः कुपिले कुन्तल मण्डले हि बन्धः अलकाकृति रग्र्यपुष्पकान्तः प्रबलश्रीदतया तव प्रसिद्धा नवदीन ऋतोर्जुरारे वनिते भाति मुकुन्दलालितश्रीः भुवनोत्तर सिन्धुभूषितो घनशैवालकवत् कचोद्भुवम् सुरुचामहितो हिमालयो दितयोद्भावित मीनलाञ्छनः सुतरामलक व्रजप्रसूनानि अलमङ्गानि विशोभितानि बिभ्रति सुरभिस्फुरित सुपुत्रिधात्र्याः सुमहाराम विभूषितो विभाति हन्त लक्ष्मी तव कुन्तलव्रजम् चामरं दधति पामरेत्रिकः प्राक्तनस्तु हरिणोपलालितः पश्चिमन्यते अपुरस्कृतं मृगैः सिन्दूरकहन्तां जगदम्बमल्ली स्वराभिरहमां कुरावलिन्ते मन्यामहे देवि कलिन्दकन्याम् गङ्गा सरस्वत्युदितानुषङ्गाम् आपीडयन्ति कुसुमेषु शरामिकाम् आत्मानमित्यखिल धात्रि ऋषेव देवः आपीडयत्यदिनम्
ಶಕುಂತಲಾತ್ಮನಿ ಅಂಧೇ ತಮಸ್ಯ ಶೂನಕುಲಂ ಮುಕುಂದ ಬಧ್ನಾತಿ ಹಂತ ಸುರಭೌ ಸುಮಲೋಭಿರಂಭ ಸಾಕಂ ಹರೇರಪಿ ಮನಸ್ ತವ ಕ್ಲೇಶ ಪಾಶೇ ಆಮೋದಮಗ್ರ್ಯಂ ಅತ ಏವ ತದೇತ್ಯನಂತಂ ಕಿನ್ನ ಕ್ಷಮಂ ಗುಣವದಾಶ್ರಯಣಂ ಗುಣಾಯ ತ್ರೈಲೋಕ್ಯಮಾತಃ ಅಜಹಂ ನಿಜಶಾಖಮೇವ ದೃಷ್ಟಂ ಕುಲಂ ಸುಮನಸಾಂ ಫಲವದ್ಧಿ ಲೋಕೇ ಅಪ್ಯಾಹೃತಂ ಬಹಿರಹೋ ಸಫಲಂ ಪ್ರಸೂನಂ ಕಾಲ್ಪದ್ರುವಂ ತು ಭವತಿ ಕಥಮಂದನೇನ ಸುಮೈರ್ದಿವ್ಯೈ ಆಮ್ರೇಡಿತ ಸಹಜ ಸಹುರಭ್ಯ ಸುಭಜಂ ಕಥಂ ತೇ ಕಲ್ಯಾಣಿ ಭ್ರಮತಿ ಪರಿತೋ ಭೃಂಗನಿಚಯ ಧ್ರುವಂ ಸ್ವಯಮಭಿಲಷನ್ ಝಂ ಕೃತಿ ನಿಷಾತಿ ಸ್ತುವಂ ಪ್ರಾದಕ್ಷಿಣ್ಯ ಕ್ರಮಮಖಿಲ ಮಾತಃ ಕಲಯತಿ ಪ್ರಭೋರ್ನಾಭೀಪದ್ಮಂ ಭ್ರಮರತತಿ ಹೃತ್ಸೃಜ್ಯ ತತತಿ ಶಿರಮೋಹಾಂಬೇ ಚಿಕುರ ನಿಕುರಂಬೇ ಜನನಿತೇ ಮನಗದ್ದೇ ಕನ್ಯೇ ಮಧುರಿತು ಸಮೀಪೇ ಪರಿಚಯ ಮರೋಚೇತ ಪ್ರಾಯೋ ನಾನು ಮಧುಪ ವರ್ಗಸ್ಯ ಮನಸೇ ಕ್ಷಮಮಿದಂ ಕಲಶೋದಧಿ ಕನ್ಯಕೇ ತವ ಕಥ ಸ್ಥಿರ ಸೌರಭ ಲೋಭತಃ ನಿಕಟ ಶೂರ್ಣ ವಿಶೇಷ ಪರಿಮಳಂ ಜಹದಿಹ ವ್ರಜತಿ ಭ್ರಮರ ವ್ರಜ ನಿಹಿತ ಸ್ತವ
kuntalam dhagare ibide mahara janisthira prakarshe kalayanti navasrajo vichitram kamale kamati saurabhanuvrittim kuntalo niyamitopi bhavatya chanchalo bhavati tamasarutya nyakkaroti parishobhitamalok utkarshamamba paripushatikaidam sanjalaye kamapi tavaka palabhadam sanjata shabham kalakavalli melanena utrekshate bhumi makas tarunindram prabdhe utshamakalabhava shaivala bharayodim chirante vatrede Srita Sikura Vargena Kamale Tulam Chedarodham Puhina Hiradoyam Sprihayate Kada Gaadham Sakhyam Kimi radikarair vindatu javati avatrotu pravrit jalamugda vina bhavamapiva purushanayana yukvam Pushpavantatmakam te Sahanivasati harshati Sampratam vatrabimbe Tadiha jaladhikanye Tanmahadarsha Leelam Bhadrata iti Kalinam Bharati Sudrtaiva Adarsha Ibimba matrayalanati Aropya Mughajana Mata Tvammukha Kanti Chauryam Anake Matsanantitam Pani bhi
సంక్రామతి సాధు సందలిని హస్తేషు తేషాం స్వయం దద్యాన్మూనం అనేన సాంహి కలుషం మిథ్యాభిశంసన్ జన విగతస్య ప్రచోజ్వలేన పద్మే వికలంకేన కథం ను పంకభాజః సరసేన గతస్య నీరసత్వం జలజాతస్య భవన్ ముఖేన సఖ్యం నదవనజమహో మహాతపశ్రీ కృతరుచితే ముఖజన్మ లిప్సమానం అపి యది తదధ శిరస్తపస్యేత్ జనవదనం కమలే భవేత్ తథాపి విజితే ననుతే ముఖేన రాజని అతి దుర్గేశ్వర మౌళి పూజ్య పాదే వనవాసితయా తపస్పృహాణాం విజయే కో విషయ కుశేషయానాం తదబ్జమబ్జశ్చ తవానన ద్విషౌ మురారి పత్ని వ్రజతః పరాభవం ద్విషాసహైకేన మిథో నిరోధినోః నయోర్ధుమస్తి ప్రభుతాద్వయోరపి త్వదస్య వసుతఃకరం ధ్రువబ్రవీమి జైవాత్రికం అయోజనిలయే యత పిహిత మందిరాయాం త్వయి అసౌ నిషి విజృంభతే పునరావృతే ఘామితే పరాచలవదే రవేర్ ఘృణిషు వా దివా లీయతే జన్మ మందిరం అశోక సంపద సాలకాంతం పురుకాంతికందలం ఆననం మదన కేళికాననం మన్యతే జనని మాధవస్త్ర
swarupa tat tat vadana mama tatha dvidha sudham shur jalada vajayata tadesha raja dvija raja ityadah padam dadhat yarthaladi achyuta priye mata saroja sadane vadane tvadiye sampullam uppalamiva achasaro visheshe chandre kalankaiva bhringa iva ravinde mande tara jyotirasau tilaka samindhe upashrita navayavam udgata shriyam priyan gunadhika manu madhyama shubham swami yushi varatilaka nanarame sudhanya bhu rukira sudha dharapyasi nalina shashinau sindho kanye saroga nabho gata tyajana kutukrati yaujatau tvadakshi mukhatmana sakhanivasata setu kritya dhuryugantare sahajariputa bhajor jatantarepi nasangatihi nayana yugala krantam karnantaryugmam adhokshaja pranayini tava srashta drishtva bhayakulamanasaha ahaha mukhamapi abhyam makrami asheshamiti lyadhati kimu paritayor dhiman sima vibhagashile bhruvau yat kinkara sarasija sanna shankaradya deva sakesha dhanujarirati dhyaste jagarti kinkarataya jagadamba nityam
छन्दानुवर्तन कृतः कुटिलस्य सर्वे श्रुत्यन्तजुष्टम् अमलोत्तम कान्तियोगादि अत्यन्तसुन्दरम् अनङ्गजनेर्निदानम् उद्भासितामरसभा महितम् मदम्ब कोणस्तु वीतनयनम् तव कृष्णरूपम् दुग्धाम्भोधिसुते त्वदक्षिविजितो राजानम् हेणो गतः त्यक्त्वा सहवपि मण्डलम् मुखजितो दुर्गेशमेणाश्रयः सत्त्वेकम् करतो परञ्च शिरसा धृत्वा दृजास्य द्विषोः दुर्गेशः स्वयम् ईश्वरोऽपि अटति खलु अद्यापि भिक्षामहो निशायाम् अम्ब त्वं नयन सुषमा मोषकमिति क्रुधा नूनं राज्ञा कुवलयम् इहाकारि निकचम् चकोरास्तच्चोरास्चकितमनसः प्रेक्षतदिदम् सुतप्तास्तत्पाद ग्रहणमधितन्वन्ति अशरणाः नयनं तव देवि वर्णरीतेः विपरीतेऽपि विपर्ययं नयाति कमलं तु समेति कञ्जगेः कथमाहुः समतां तयोः कवीन्द्राः प्रमाणेन समुद्रकन्ये सीमाश्रुतेः सङ्कुचिता तव भूति न तत्र कैमुत्य न यात् कथञ्चित् उन्मेषमृच्छत्युपमानवार्ता अमर्षाल्लोकान्त स
स्वसुहर नीलोत्पल धृतो अपि श्रुत्यो सीमां कबलयति ते नेत्रयुगलं कृतः कल्पे स्वार्थिं न परमपराधः फलति तति विपक्षाणां पक्षीकृतिरपि विषादाय भवति त्रैलोक्यसन्त्रायिणि तावकीनः ध्रुवं कटाक्षो धृतराष्ट्रजातः कल्याणि कर्णप्रणयी कथं वा पुष्णाति कृष्णार्जुन दीप्तियोगम् आकर्णदेशाति उदितप्रकर्षम् तवाक्षिमन्ये अतनुबाणरूपम् यत्कण्टकम् वेङ्कटनायकस्य धैर्यात्मकम् कृन्तति सिन्धुकन्ये गुप्तावनेषु विचरन्ति सुहृद्यमीनाः कस्यापि दो कुवलयेषु दिवाप्रकाशः राज्ञो बिभेति जगदम्ब कुशेषयारिः कर्णे जपे जयति नेत्रयुगे भवत्याः आस्वादने कृतरसौ अधरामृतस्य मातस्त्वदक्षिबधूपौ बतमार्गमध्ये नासाख्य चम्पकम् अवेक्ष्य निवृत्तयत्नौ दृष्टे सिताग्रहणतः सरलौ सदा जातोन्मेषौ मुखरुचिसुधा सागरे सह वकीनौ नेत्रात्मानौ जननि भुवनौ जीवनौ दिव्यमीनौ न्यूनाकारान् भगवति निजा प्रेक्षया राक्षसारेः चक्षुर्मीना
kabalaya ta it yesa jati swabhava Uvannante sindhru kanye nirundhati Atankam maha karanna patanka yugvam Nrityam teenam yatra netra jyutinam Dalam nila grava bhavan vibhakti Pushana karne swarna tatanka bhusha Vesha adinde Pranamadarena Satsamityati Eva Devi Prasadam Nityam Dhatte Netra Panche Ruhante Trailokyamba Tvadvatam Sottalante Gunjam Gunjam Sancharam Chancharikaha Kinyahatashte Kanta Sandeshahari Karna Abhyarne Kama Mantra Artha Tattvam Kachit Bhati Vatam Svakopalamayi Kalyana Patanka Sati Pratarashrita Karna Dhishnya Nihita Prayash Shatagni Rame Tadratnagni Ruka runaha smriti bhuva tasya mukhat preryate lolam vayasa golakah pranayino Durmana Varmardana Kamsarahatehe Chatumadhvi Jaraiste Karnau Purna Varna Vendra Sanye Janantasat Sannidhau Chancharikaha Chanchuryante Novatpalam Tatrahetuhu Grastavatam sakuvalayam Drigyugam upakuda dalirava nishate Madhvasu
chora iheti pravadati kila karna patra mitraya imama vama shruti mindire tava suvanti santaha smriti janma karanam shiraksya mushyaha sumano bhiranchite chakasti drishtir jagata madhishituhu tavadvitiya shruti ruchakahi rasahu ananga bhava lukuna gunam buthe vashe nidhayaitam ashesha sheshinam karoti matas tavakarma karakam divya karna suvarna kuntalmaye deepagni kunde jvalati ratnangara ghane harer dhriti mayim Mahutim tavake Dhringadhvaryo Anangadikshitavrito Jantara mantran japanit Varasher duhitah pradakshina vidhim varan vidhatte bahune devanam madhuram svatak Suti vato Devi svato sundaram Madhrik balaka jalpitam Chajagati mata Shruti yatite Satrajyam tadavas ameva charamam Satulyatam gahate muktam shuktishu mauktikam ghanapayo Satu naivanyatha Thuran mukta kanti Thupa salilam Agriyarunamani Prabhat kalharadhyam Priyanayana Neenaika saranam Hatashesha
क्लान्तिम् हरिद्रुपल नीलोत्पल घनम् तटाकम् तापयन्तम् उषसि सेवे परमे सुवर्णताटङ्क मुनिश्रुतौ स्थिरः प्रपन्नमुक्ताभ्युदयो दयो दधे प्रकाशितार्तिस्सरणिः प्रिये हरेः चकाशिते चक्रधराभिनन्दितः तिलप्रसूनम् तुलयत्यसौ जगति सवित्रिनासा तव सारसालये तदञ्चलोदञ्चि तुषारविप्रुषा समा नासातवसौ नववंशवल्ली कासारजवासिनि कात्रशङ्का प्रलम्बते तत्र यदम्बमु फलं बतेदं गलितं हितस्य श्रीरस्य कान्ति जलधौ सविभाति नासा सेतुस्तवद्भुतगतिः कलदेनयस्य नाथ समेति न विदेह जयान्वयं हा लङ्केशपाशकलनात् अपयातधैर्यः भ्रूसूत्राभ्यां ऊर्ध्वमाबध्य निन्वन्ति नासावंश स्तम्भमम्भोधिजेते तत्र स्थित्वा ताण्डवं संविधत्ते चित्रक्रीडं चित्तभूर्नाट्यजीवी दिव्यं ददाति नवकम्पकम् अम्बगन्धम् त्वद्घ्राणजन्मनि तदेव सुधाब्धिकन्ये गृह्णासितं बहुविधं कृतिनो ददानाः जन्मान्तरे समधिकं
विभवं लभन्ते मदन जननी नासा मोक्षिकं वेद्मि मल्ली मुकुलमिति सुगन्धि श्वासमन्दानिलेन अभुपर्यदस्रम् तद्विकासप्रतीक्षन् दृगलियुगलमेतति दृश्यते सावधानम् हसितरुचि सीतां शुकं वसाना श्वसित समीर नटेन नाट्यमाना जनयति जननि त्वदीयनासा मणिगणिका मधुसूदनस्य मोदन् मुखविधु मथुराधरोष्ठ सन्ध्या परिसरसीम्नि हरिप्रिये भवत्याः भजति जननि नासिकाग्रमुक्ता फलमिहतारम् उदार तारनीलाम् स्वरिपुरदधिया विविक्षु नासा विलनिव मौक्तिकम् एतदग्रलग्नम् सरसिद्धसदने निजप्रतीप श्वसितनिवारितम् अम्बकम्पमेति भवति स्मित चन्द्रिका रमे भवती सुन्दर दन्तरश्मिभिः भवतीयम् अकिञ्चनस्य मे भवतीव्रातप खेदशान्तये हसितं भवदीयम् आद्यवर्णम् जहदेतज्जननि स्वरूपगत्या विदधे विधुपाद जात्रमैत्रीम् अतिमन्दस्य किल उचिताधराप्तिः मनोजमातस्तवमन्दहासम् मन्ये मधुध्वंसन कीर्ति विसृत्वरम् त्वत् रसनाग्रवृत्तेः
Sukuram Supuram Nasorumautika Grini Dviguni Kritena Hasodaye Mahasata Sushumam Himam Shoh Hahanta Sundari Savadhara Bandhu Jeeva Padme Parishthutam Atikata Patalatvam Bandhu Kantiriva Pashtima Sanjarage Padmalaye Spatika Bha Iva Padmarage Pratyagra Pushpasushumevata Pallavagre Bhati Smitad Juti Rasau Hadhare Bhavatya Swadvi Sudha Smita Mishena Sudha Jikange Pratyakshatas Tvadadhare Paridrishyate Bhu Siktayaya Savasada Swadate Chatu Mata Shubhaya Manase Madhuvairinopi Mridvikeyam Nakhalu Bhajate Mridvikarat Vishesham Manye Puram Malina Malina Akaram Makarandam Matarnaiva Kalayati Sita Madhuri Sadhuriti Hanta Hanta Tavasuvacane Bhati Mocha Mumocha Hrithva Vatam Rasamasa Drisham Hanta Tundre Kshavaste Gudham Vakhe Jatara Kuharam Patava Dudhavanta Sankrishrate Dadati Chapunar Darita Daruyantraihi Matar Deheyam Swayamadadatam Mardanam Mardavaya
अभ्यातं च क्षीरधिमिन्दो रमृतौ वैः आमत्यैनं देवि मथा ते क्षुमयेन तस्माद्देवैर् यद्युपनीतं न वनीतं तिक्तीकुर्याति उक्तिरियन्ते तदपि श्रीः मातः समस्तजगताम् असीमाधवीत्वं मन्ये तवाभरदलं मृदुलं प्रवालं दन्तावलिं सुमनसाम् सतिमुल्लिखामि स्वादूनि वेत्मि च मधूनि सुभाषितानि मातर्भवन्मुख मयूख सुधाभिमग् बिम्बाधरामृतमभूत् वचनामृतं च आद्यं तयोः पिबति सादरम् आननेन श्रोत्रद्वयेन परमं परमः पुमान् स्वः परिहृतभवशब्दात् भारती पावकीना परिहसतु निकामं कालकण्ठाभिलापं श्रुतिपथमधुरेयं सिन्धुकन्ये कथं वा शुकमुखपणितीनां दोषमाविष्करोति असङ्कोचां मोचा मधुरिममतो मोचनविधौ अनीचां देवाताम् अहरहरहं मौमिलहरीम् उदूहे यां श्रोतुं कुतुकमुदधे पुत्री दधति श्रुतिभावं चक्षुः श्रुतिपतिदृशां विंशतिशती पर्याय शर्करायाः
श्रोतं तादृशं साक्षी भूनां सुरतरु सुमनो माक्षिकाणां विकारः पुण्ड्रे क्षूणां प्रणाली अरिणतिरतुला नारिकेलोदकानां सोऽयं नालीकृतेः जयति तव सम्पदा सम्प्रदायः सुप्रासब्धे सहजा हिमांशो मातः प्रियः त्वं मधुराधिपस्य तथा विधाया तर्वकेन वीतिम् आचां तमोचां प्रवदन्ति वाचां द्राक्षालिरादौ किल रूपयुक्ता मध्येधिकेक्षु प्रभवा सितत हास्यासुधापि अग्रजनोपयुक्ता स्वागौरवे जागृतिवाग्रसेते निःसारवंशजठरे न्यविशन्तहन्त दन्तद्युतिप्रतिभा तव मौक्तिकौभाः मातर्द्विजं व्रज विरोधितया स्थितानां मातङ्गमौलिकलनपि उचितैव तेषाम् रमेरसज्ञाञ्चल शारदायाः रदावलीते रमणीयरूपा मधुप्रतिक्षेपि मनोनुकूले मन्दारमालेव शुभा विभाति प्रकाशते सज्जघनस्य मे त्वयि प्रगल्भशोभो दयिनी रदावलिः रमे मुकुन्देन किला मुना धृता द्युतिर्यदीया
sahasonmihanmuda apti kritanam amukena hardati sada mukundena sada dhritanam Shutidvijanam Nanutavakanam Muktakritir Vishva Savitriyukta Hantarastamasam Dishantukamale Danta mudanta vataha Yeshudama japa Sadrikharasana Chayo parattam shushur Uchaif Prima Dadima Prama Vashati Utpitsu Kelishuka Pratyavartana Kheda Nisvahataya Tanir Visheharuna Kanye Sindho Tapi Mridvi Suhurdhyam Dadya Dvidya Tvadrasajnya Manohodhya Yatra Vyakto Tima Vattima Taha Vatam Devya Nitya Nritta Dhikhatam Prahva Dhikvam Tavatu Sharani Kurmahe Sharmahe Tum Raga Adagam Shupachitavato Rakshitum Ya Ramenaha Varam Varam Vrishagiri Patehe Kopalopa Nurupaha Sukti Rukva Niyatamayate Shonimanam Shramena Kamsa dvisho mahishi Kamana chandriketi Dosham vihaya rasanam Avanatmikante Prat Sati Padmaja Vadhur Vanajau Kasaste Sandhya Divadhikavana Chiti Veti Bhuya Abhyarchataram
अनघवान्मय रूपं रुचा पुलि प्रसारद धीरदाया वंदी भवत् रचित तुम्मु नारदाया वंदे तवाम्ब रसनांचल शारदाया मुकुंदकांते मुखपद्मकांते कवाधरोयं करुणातपोवात् आनंद कल्या वसरे मुरारे आविर्भवत् साधरुणोदयोवात् वैकुंठकान्ते वचनाधरौ वक्तेतवार्तां अमृतावतारौ आद्ये तु वर्णः शुकलालितो भूति अन्त्ये पुनः किं शुकलालनीयः रागावदेरपि प्रबाधन जीवकस्य राजीववासिनि निराकृत पल्लवस्य अक्षैर्द्विजैः परिचयाति अमृतस्य रीतिम् आरोहत समुचितः अरुणबिम्बभेदः बिम्बोष्ठयोः पृथगवस्थितयो कदाचित् सन्धौ कृते जननि साधुपदे निविष्टैः ओष्ठस्तवैष वितरन्ति निज मुख्यवर्णम् बिम्बाय लुम्पति च तस्य जघन्यवर्णम् तवरदवसने गुणोत्तरेऽस्मिन् अधरपदस्य विरोधिलक्षणैव अमृतकृदपि माधवो मुनीनाम् अमृतमुपैतुम् अमुं निषेवते यति हरिगृहिणि हरिद्रा लिप्तया शम्पया ते
तनुमतनुतरेधा सप्तकार्तस्वराभान् अधरमतटतक्रापि अम्बलिम्पन् सुधौघैः अनयदनडिमानम् सोनिमानम् प्रायस्ते जगदम्ब चुम्बनविधौ बिम्बाधरालम्बनम् संक्रांतं मधु नंदनंदन मुखे संगीत काले पुनः तस्मात् वेणुमवाप तद्गत रसास्वादी तदादिशया वंशान् कृष्णपुरन्ध्री रन्ध्रयति किं तद्वंशजातानलिः विद्वज्जनैः रुचिर विद्रुम पंक्तिरेषा विज्ञायताम् मदधराति अधरा किलेति प्रत्यक्षतः प्रकटनाय पयोधिकन्ये कंठे बिभर्षि किल विद्रुम मालिकां त्वं कपोलौ ते भातः कनकमय पातङ्क सुषुमा जराघातारतौ जन जननि यत्रैव निहिताः अति प्रौढेन्द्र द्वित् परिबृढ वपुः पातनखराः समाख्याम् अन्वर् दधति नर सिंहस्य नखराः कान्तौ मातः कपोलौ तव यदुपगतम् कर्णरत्नांशु पूरं संप्राप्तं चुम्बनेषु प्रियतमवदनापि अम्बताम्बूलरागम्
मत्वाहस्तांगुलीभिः त्वमरुणरुचिभिः भाजनैर्द्विस्त्रिरुक्तम् तं दृष्ट्वा दर्पणे श्री भरनमितमुखी हास्यसे प्रातराल्या पाण्डिम्न हसतेव कैटभरिपुः पाणिस्थशङ्खेन तम् पद्मावासिनि पर्यजीह सदसौ श्यालं हि जैवात्रिकम् हित्वेषं प्रभुरित्यमुं प्रति परीहासाय वस्त्रात्मना जाते नैव मद कृतो हिमरुचा त्वत्कन्धरात्मादरः अन्तःस्थोष्मोद्धारातिः गृहीतमखिलाम्ब कंसदमनेन पाञ्चसरजन्यमभितः प्रतिगर्जति कन्धरा त्वदीयेयम् चक्राः स्वतामुपगतम् स्तनमुन्नतम् ते वीक्षातिति क्षुरयम् उच्छ्रयवां ततोऽपि कण्ठ त्वमेत्य शिरसा निजभुक्तमुक्ता हारं च वाहयति तेन तवाम्ब शङ्खः जलस्त्रिलोकी जननिस्तनौते कथं पयोजे कथयत्यशेषः चतुर्मुखादि अर्धकजीवनाय जातं तयोरेव पयो हि भूयः अमृतकलशव्यूहेषु आत्मोद्भवेषु अयोधिना त्वयि कुचमिषौ द्वौ निक्षिप्तौ विवर्धयितुं जगति अमृतसहजे यद्
धनोल्बन पांडिम द्रुहिनरसना वासात गौरी बभूम सरस्वती नदातु चेत वर्ण विपर्ययं गतौ गुणोत्तरौ कंदुक कंचुकौ तयोः स्वमित्रमाद्यम् कुरुते रमेन्तिमम् बिभर्ति मूर्धना त्वदुरोज भूमि भृति पुरस्त्वदीयांग पुरा प्रवेशे पुराण गोपाल धृतावनंग उरोरुह क्षीर घतौ सपश्यन् उच्चैः सरां नन्दति सिन्धुकन्ये पुष्पेषु पूजा विधिमाचरिष्यन् पुण्याः कुम्भा विवपद्मनाभः पयोनिधे पुत्री महाक्षतैस्ते पयोधरावम्ब परिष्करोति परानिमौ उन्नतिमस्तुवाते स्मराम्ब सद्य तनभूभृतौ ते चराचराणाम् अधिकोऽपि चक्री करार्पणम् देवि ययोः करोति हन्तस्तनौ तव विभाग कथानभिज्ञौ कन्दर्पमातः अत एव करादिषु त्वम् अङ्गान्तरेषु पृच्छगाभरणम् ददाना हारं द्वयोरपि तयोरपृथक् ददासि मुष्णाति मेदिनि भृताम् श्रियम् उन्नतानाम् सूर्याश्रितम्
परिहसत्यपि साधुतक्रम् ऊर्ध्वं च पश्यति रमे त्वदुरोजयुग्मम् ईदृक्चरित्रम् अविवेकिनि नैव चित्रम् उच्चैरपं वाज्यवतीर्ण शक्त्योः भूयांसि पातुम् क्षमयोस्पयांसि महाकर्महार समृद्धि भदोः युक्तं हि पीनत्वम् उरोजयोस्ते विवेकवार्ता विरहेऽपि पद्मे गुरुत्वभाजोऽस्य कुतद्वयस्य गिर्युत्तमाः बिभ्रति शिष्यभावम् क्षमाधराणाम् क्षमवेतदेशाम् रमेकराभ्याम् रचितार्दनस्य त्रैलोक्यभिक्षोः अतनु प्रदानम् तनाबुदारौ तनुत तवेमौ त्रिणीकृताष्टापद शैलशृङ्गौ कुतौ हिरण्याचलसम्पदम् ते प्रह्लादहेतु नियतं भजेते तनोति मातः तत एव नूनम् नृकेसरी तत्र नखक्षतानि उत्तुङ्गयो तुल्यमुरोजयोस्ते गदन्ति खर्वम् कथमम्बकुम्भम् तत्कार्यभूतः प्रथय त्यजस्यः तत्र स्वहेतौ परिमाणमेतति रतव्रतारम्भ कृते रतीशः
हरिद्रयालित्तम् अधोक्षजाय महासर्वे मङ्गलनालिकेरा युगं ददति त्वदुर्जरूपम् पुरोजयुग्मम् तवयुक्तिभूम्ना करीन्द्रकुम्भौ कथयन्ति मातः आभाति तस्योपरि मौक्तिकश्री रोमालिशुण्डा च लसत्युपान्ते तवायमम्ब तनयोत्सखायो दधाति कुम्भौ शिरसेति नूनम् ग्राहग्रहाति त्रातुम् अहो गजेन्द्रम् वराहते क्वापि पुरा विरासीत् चन्द्रेण चक्रमिथुनम् कृतविप्रयोगम् त्रासादपेक्षितः तदीयजनावलम्बम् वक्षोरुभ द्वयमिषेण विधुस्वस्ते प्राप्याङ्गमृच्छति निरन्तर सङ्गतिं प्रति सोढुं कराभिहतिम् अप्रभवं वचूना द्राक्षं दुपः तनतयाम्ब तवावतीर्णः तत्राप्यसौ भजति शौरि करोपमर्दम् क्षिप्तः सुदृग्भिरयते क्व न मर्दनानि नित्योल्लसत् घुसृणधातु निवेशहृद्यौ मातः तव स्तनगिरी जयतः कठोरौ अध्यापितं कठिनताम् अरविन्दनाभे
आलिङ्गनेषु किल येन भुजान्तरालम् घटिकाशत विश्रुतोक्षयम् घनसाहित्यम् प्रदत्तनद्वयम् कुरुते कविचक्र निर्जयम् कमले कान्तर्गुरु प्रभोदयम् सुरत रुचिरलीला शोभितो सावीति श्रीः पृथुल कुटयुगं त्वम् प्रेयसे देवि दत्से सतु तदपि गृहीत्वा चापलादं भवन्ते हरति परहिरण्यम् हर्तुरेष स्वभावः उन्नमत्सरम् अनुन्नमत्सरम् कन्दुके कलश सिन्धुकन्यके दीनतोषितम् अतीनतोषितम् भाति ते युगम् पुरोरुहे रहो उदग्रहारम् उचमण्डलम् ते जनार्दनो देवी जगत्यधीशः निपीडयत्येष करग्रहेण कारुण्यवार्ता को हिरण्यहर्तुः मदम्बोऽध्यायत माल्यदृष्टे तमस्तनद्वन्द्व गिरीशमौणौ निकाम उद्वृत्त कया निपत्य लुखत्यसौ हार सुरस्रवन्ती दीनस्तनस्ते कमले शिशुत्वे पद्मासनः सोऽजनि नित्यतृप्तः सदा
स्वाद करस्तुमता हारंब के नाप तथाभिधानम कल्याणी भावक कुचाग्रजाग्रते प्रत्यग्रहार स्फुटमौक्तिकानि प्रायसुमेरुं परितश्चरन्ति तत्मुन्युगुनीव परिस्फुरन्ति स्तनयोरनयोः सवाम्बुराशे अनये दिव्यति दिव्यहारयष्टिः परितः पृथुला रविन्दकोशौ प्रचलन्ति कलहंस मालिकेव मदनातवदे मदम्बदेः तवदाहे कृत वल्लिका विमोहे नवपल्लव फुल्ल पुष्पभूयम् यदुपर्यङ्कुलयोः लताश्चयन्ति अम्भोजबन्धुरयम् अम्बुरुह दवीयाः तत्सन्निधिं जिगमिषु तनये तयोभेः अम्भोजमम् तवः स्वतयावतीर्णम् सौवर्ण अङ्कणमिषाति निकषासमिन्धे आम्रेडित त्वत्करपद्मरागैः अत्युज्ज्वलैः कङ्कणपद्मरागैः लीलाशुको दाडिमबीजलुत्थो विश्वम्भर प्रेयसि विप्रलब्धः कृताञ्चनौ काञ्चनकङ्कणस्थ सक्रं
Sundaragara Mahasarangaihi Kalyani Pani Kanata Karamte Shaivala Manadhi Srivaravinde Indhe Tavaka Pani Shornita Dhara Kalyani Naisarkika Padme Kanchana Padmaraga Kirana Shreni Bhiratyayita Tat Samrudha Vidalalochana Suhrit Vaidurya Viksha Bhayoti Gacchadvibhrama Kiravarana Ghanayasena Chamredita Kanchi Kavindra Kavanadati Komalante Kalyani Panitalam Ambujanabha Kante Ashvantam Arthishu Bahushvabhitanyamana Dhanashramati Arunimanam Upaiti Noonam Nakevalam Naganakeshakante Hastonanu Svarnagato Dhikaste Yam Sampradani Kurute Sanisvam Sopikshitau Svarna Gato Adhikasyati Asavanashtapadam Arthinam Drati Ashtapadavasa Murhavidhaya Apatkacha Duragan Abhikandi Karoti Kalyani Rastvadiya Dina Dhanaihi Tvatkara Jadupataihi Devi Sade Svarnavatram Prapanna
सिन्धुकन्ये नदीनाः चित्रं नित्यं भान्ति लक्ष्मीकुमाराः क्वणकनककङ्कणोल्बण मणिघृणिश्रेणिका महासरिदृगञ्चितम् मकर्मस्य रेखामृतम् प्रसह्य मधुनाशनम् कृतवतैव कृष्णेन ते सर्वां बुरुहमिन्दिरे कलितपीडनं राजते स्वर्णस्फुरत् बहुविधोर्मिकम् अधिकन्ये रत्नाकरं तव करं निगदन्ति सन्तः आत्रान्त सर्वभुवनो हि जनार्दनो दुर्धर्षतां व्रजति यस्य परिग्रहेण पालकं सुमदसां तव चिर चार्यमद्धितनये समाश्रये पञ्चशाखमिह भव्यकल्पकम् धनवारिपद पोषणक्षम् जननि मृतकादिः स्वधमारक्तैः विधुमुखि निहितस्ते व्यर्थमे मर्मिकासु प्रसृमरवरदीति अङ्कुरैरङ्गुरीरान् तर्हि भजति यतो पद्मराताविशेषम् राजं रमे सर्वकर्णाङ्गुलि सङ्गलब्धम् वीटीमुरम् अकमुखे प्रकट
स्वीकरोति मुक्ता अवर्ण नव शोणय मागवली वर्णात्मनो न खलु राग कथान्यथा स्यात् भवान्धकूपे पतिताय मह्यम् दुर्मोच कर्मोच्चर कर्कशाय करावलम्बम् कमले ददाति पदं चलन्ते तत एव रक्तम् दधति नखास्तवाम्ब तनुहे मल्सा भुजा रुचिरकरारविन्द चलदङ्गुलिकोटिजुष सरजसरस्वती झरसमापतनोपनतः रजतनुवीटिकाञ्चल समुज्ज्वल फेन तुरा समाननामा सविधुः समानशे दशेह भावासि इति मातरीर्षया प्रशस्तयोस्तावक हस्तयोर्विधुः दशावतारान् विदधे नखात्मना विभाति वाराशि वरेण्यकन्या प्रशस्तहस्तान् लसितो नखात् विधुर्विचित्रागम एव दूनम् मासौ तुलामेति यतः तदापि क्षत्रम् तदेव कथयन्ति बुधाः क्षतेभ्यः यत्रायते यदुपतेर्दयिते ततोऽहम् यत्प्रत्युत क्षतशतम् तनुते प्रियाङ्गे नक्षत्रमेव तदवैमि नखं त्वदीयम्।
पापोरुद्राक्षभुजान्तराल वसते पद्मालयाश्चिरम् पान्योर्दक्षिणवामयोः स्थितिमती पद्मे दिशेताम् श्रियम् यत्र हीकम् हरिदृश्ययोर् मुकुलितम् खेदाद्दक्षिण्यवते योगोत्थापि ध्रुवमन्यतेति हसितम् दाक्षिण्य शाल्याश्रयाति रोमालिं द्राक् उद्गतां नाभिरन्ध्राति व्यालीं विद्मः पद्मगेः भवत्याः गाढोरोच स्मेरहाराग्रजाग्रति रत्नं नूतनं तच्छिरस्यम् प्रतीमः शौरे सूरात्मनोक्ष्णः समजनियमुनेति उद्गतेर्ष्येव गङ्गा ध्याताङ्घौ तस्य गौणी किल तदपि तव अपत्यते त्यत्र निन्दाम् तस्या कर्तुं तवासौ किमधमदुदरे भामजा रामराजी व्याज विश्वान्तपत्न्या विदुरुदरभवम् मुख्यवृत् शपत्यम् जेतुं कंसरिमाराति व्यवसितमधिकाम् आजि सद्यस्तनक्ष्मा भृद्भ्यामभ्याशदेशे तव जयति तयोः रामरूपा शतघ्नी दत्ते नाभि प्रमे सत् जघनधरणिभृ मण्डले यं मुखोद्यते तप्ता यः पिण्डपात
इति श्रीः सामुज्झत् तत्र रज्जुम् नतेश उपरतिः शम्बर ध्वंसिनस्याति ऋत्विग्रमे रतिमखे ननु यौवनात्मा नाभिर्बिलावत् युतोदर वेदिकायाम् रूपं तनोति तव कोमलता स्वरूपम् शङ्केस्य सङ्गतं पुरोजयुगं चषालम् रतीशमातः तव रोमवल्लिका मयि मनोज्ञा यमुना पुनातु माम् वरित्रयं यत्र तरङ्गविभ्रमम् बिभर्तिहारांशु छयश्च फेनताम् स्तनाद्रिभाजि स्थिरहारशोभा सुदाम्बुधौ प्रोमलता मुरारेः वटच्छदस्याति उदरं तवाम्ब वणित्रयं चित्रम् इहोपधानम् नाधीसरो रोधसि नारिकेल द्रुमभ्रमम् रोमलता ददाति तदग्रलग्नौ तनुतस्तव श्रीः स्तनौ पुनस्तत् फलयुग्मशङ्काम् नाभीसरक्षिरमगाधतरम् विधाय नारायणप्रणयिनि श्रमिणा विधात्रा रोमावली तव विभाति तटे तदीये क्षिप्तेव तत् खननहेतु रयशलाका सरितो गिरितो वतीर्यनिम्नम् प्रविशन्त्यम्ब
तवात्र नाभिगर्ताते तनुलोमलता कलिन्दजाहो स्तनशैलान्तिकम् आरुरुक्षतीव दायादः पितुरेष नाभिकमले दामोदरस्यैधते धाता एव मसूय एव जननी प्रेप्सु ततोऽप्युच्छ्रयन् नाभिकूप समुच्छ रामलतिका नालाग्र जाताद्भुत स्फारोरोज सरोजकोशयुगम् अध्यास्ते सुतस्ते स्मरः जित्वा जगन्ति विशिखैः जगदम्ब चैत्र सम्भं तवाङ्गभुवि स्वामलताच्छलेन मिन्वन् मनोजनृपतिर्चितलोकसङ्ख्याम् मूले किमस्य तिसृभिर् व्यलिखत् वणीभिः जगत्त्रयी चेतनजन्महेतौ वलित्रयी भाति तवोदरेऽस्मिन् नारायण प्रेयसि नाभिकूप निपान सोपान परं परेव स्नातस्य नाभिसरसि ध्रुवमर्धिकन्ये सञ्जग्मुषो रतिपति व्रतिनः समाधिम् आषाढमेव कलये तव रोमराजिम् आस्यं वलित्रितयम् अस्य च दर्भकूर्चम् नाभीवापि सविधभुविते यौवनारामवृक्षै न्यस्तं रोमा वलिमयघटी यन्त्रदारु स्मरेण
मूले तस्य स्फुरति रचितं पादविन्यास हेतोः सोपानानां त्रितयमुदधेः पुत्री वल्यात्मनाकिं दीर्घं नाभि विवरसरसो देवि गम्भीरिमानं स्पष्टं द्रष्टुं वृषगिरिपते रक्षमावक्षमीनौ गाम्भीर्यैकपदमपिरसै पूरितं मानसं यति तस्य स्वैरम् अतति जनधेः पुत्री तत्रैव नित्यम् आश्रित्य सज्जघनहस्ति गिरिस्थितायाम् पञ्चायुधो धृषमुदञ्चति देवि काञ्च्याम् नाभिमनं प्रसरसि कमले खगेन्द्र स्तम्भं च रोमलतिकाम् बलिधिष्ण्यभाजम् जघनपुलिनवत्याम् केशशैवानभाजि त्रियुगनयनमीनैः कृष्णया सेवितायाम् त्वयि रसभरितायाम् दिव्यसौन्दर्यसिन्धौ मलिनमुखि विधत्ते नाभिरावर्तशोभाम् त्वन्माध्ययष्टिम् परिवेष्ट्यशेते नाभिबिलान्ते रशनापृदाकुः असावपूर्वः कमले यदीयानि अङ्गानि सर्वाणि च रत्नवन्ति मध्यात्मना जननि शब्दगुणेन योगाति जग्राह शब्दमतुलम् रशनागुणस्ते शौर्य
संगति सुखम सुशब्दैः तुष्ट्यै विशिष्य किल शिष्य गिरो गुरो स्युः रतितंत्र रहस्यमम्ब शब्दैः रमणीयैर् विशदं प्रकाशयन्ति रसमैव रतिप्रियस्य नूनम् रशनाताविति लेखक प्रमादः उपाश्रिता मध्यममब्धिकन्यके निजप्रभाभिः शमितोत्तमस्थितिः असौ कृतश्रीमदनाधरारमे न मे कला न प्रतिभाति मे कला यदनन्तपाणि निहितं सुमत् ध्यमे वलते सुवर्ण मयसूत्रमम्बते गुणवृद्धिमान् प्रकृति शोभनो मुनः नियतं सुशब्द नितयो विधीयते श्रुतिमञ्जुनाद नितयैरभिरामा सवलग्ननाभि जघन ज्युति हेतुः विलसन्त्यनन्त सरसाक्षियुगाय स्वदते मुकुन्द दयिते तव काञ्ची काञ्चीं मुक्ति क्षेत्रमाहुर्जगत्याम् इन्धे चित्रा तावकी देवी काञ्ची अप्यार्याणाम् योगिनां मोक्षहेतोः क्षेत्रो यस्यां बध्यते तार्क्ष्यकेतोः लब्धवासम् अधिकाञ्चि देवि सति रत्नजातम् अभिजात दीप्तिकृति कंसहिंसन कटाक्षपात्रताम् विन्दतीति
ఇవాత్ర విస్మయ అల్పాదల్పం త్వద్వలగ్నం చ లగ్నం వాసస్తస్మిన్ అర్థత శబ్దతశ్చ అంబ స్నేహాతి అంబరం వీక్ష్యతాంచీ దంభాద్విద్యుతి తత్ర విద్యోతతే కిం క్షపదాదృణుతస్తవమధ్యాతి అంబరమేవరమంబరమేవ అస్య హి వైభవం అస్త వివాదం విప్రతిపన్నం అనైంద్రియకత్వం అంబప్యదస్తవ వలగ్నమివాంబ పాంచీం అప్యంబరం సనభరం చ విభర్తి యుక్తం ఆహుర్యతో ద్వ్యణుకారణం అప్యణుంతం ఆధారమత్ర కతిచితే జగతోఖిలస్య కార్ష్యం దృష్ట్వా కమలనిలయే నేత్రమేకం భవత్యా దత్తం మధ్యం ప్రతితవపతి తత్ర తు స్పర్ధయేవ నేత్రద్వంద్వం రుచిరమదిశతి తద్విచిత్రం జాతోప్యేష ప్రథయతి కథం సంపదం శంవరే అయోజనాభ ప్రియపత్ని విష్ణు పదారవింద వ్యపదేశమేవ నిరీక్ష్య మధ్యం నిజమేన తత్ర నేత్రం ముదాత్వం నిదధాసి నూనం నేత్రేణ నీరదిధి పుత్రి నితాంత్రయోగాతి
मध्यम न चाक्षुषमिति क्षममेव मातः आसन्नतापि नितराम् अतिदूरतेव प्रत्यक्षताम् प्रतिरुणद्धि यथाञ्जनादौ अत्यल्पभावात् तव देवि मध्यो हरेः कटाक्षाविषयो यतो भूपि अतुल्यकल्याण गुणाश्रयस्यापि अजस्रबन्धोऽस्य किलानुरूपः सुराषदश्री प्रथमे निदानम् उपेन्द्रसन्तोषकृति अभिगम्ये वलग्नमेतति रुचिरोरुरम्भा विलग्ननेत्रम् कलयेव लग्नम् परमादिषु मातरादिमम् यदिदं कोशकृति आहमध्यमम् अमरः किल पामरस्ततः सबभूव स्वयमेव मध्यमः अधिकाञ्चितया अभिवृद्धिमत्यापि अभिजातश्रुति मञ्जुशब्दपङ्क्त्या अतिभङ्गुर एव शून्यवादम् न जहौ माध्यमिक क्रमस्त्वदीयः जनदि स्मृति जन्म मूलभूतम् तनुमध्यम् तव सन्ततानुमेयम् तद्दिहोपनतम् पुरस्तनाङ्गी कृतसद्गौरव दर्शनानुरोधापि न परं तव रम्य सीधुमित्रम् वचनं पञ्चमभूतम्
अधिकं ये अपितु स्फुट मेखला कलाप प्रसर शब्द गुणोज्वलं वलग्नम् प्रबुद्धदीप्तौ प्रबलागमं ते हसत्यशेषाम्ब गुणौ नितम्बे अन्ते वसन्तस्य तु मध्यमोऽयं स्थाने समातिष्ठत शून्यवादम् मकरध्वज राजभद्रपीठम् पुलिनं भूषण रत्नकान्ति सिन्धोः जलजायतने पृथुत्वदीयम् जघनं यौवन हस्तिमस्तकं वा कामाङ्कुशेन कलितक्षतम् अच्युतेन पाच्छोधिपुत्रि पृथुलं जघनं भवत्याः हस्तीन्द्रमस्तकम् अपूर्वम् इदं यदस्याः हस्ताबुभौ लसत ऊरु मिषादधस्ताति प्रकाशय पद्मगृहे मदावः हरेरनेकाकृति नेत्र सम्पदः शुभोरुरम्भा द्वयशोभितं दिवं जयत्युदारं जघनस्थलं तव करस्थीकर्तुञ्जाम् भगवति तवोरु श्रियमसौ करी नित्यं काङ्क्षति अभिलषति तामेव कदली अपस्थाम् ईर्ष्यातः प्रसभम् अभिमथ्नाति कलभो द्वयोरेकत्रेच्छा
जनयति मिथो द्वेषवर्धिकम् प्रकृति सब दर्शिता मृदूनाम् नितरामुन्नति भाजिनी चकेच प्रथते समता यतस्त्वदूर्वोः करभे देवी करे च कुञ्जराणाम् करभः कलभ प्रशस्तहस्तः कदली चाप्युरवः शुरम्बकान्त्या न तु तत्र च मुख्यवर्ण दैर्घ्यात् कथयन्त्यूरुपदम् त्वदीय सक्ष्णोः तवोरुलक्ष्मीम् द्विरदाकरस्थाम् कर्तुम् कृपाशाः मधुपाय मत्ताः दिशन्ति दानम् तदपीष्टसिद्धिम् मातम् अपात्रार्पणतो हि मार्क्षः असावसारोऽन्तर् अतीव कर्कशो मलिमषष्टः परि कौञ्जरः करः इति त्वदूरु हसतो हरिप्रिये करिण्यपास्ते करभस्तु दूरतः विबुधास्तव वर्णयन्ति जङ्घे शरथी दाशरथि ये स्मरस्य न वयं बहुमन्महे तदेतति न हि पृष्ठी कुरुते मनोभवस्ते प्रमिलन्तु शतानि काहलानां शरधीनां समुदेतु वा सहस्रम् कमले तव जङ्घयोस्ततः किम् शतमन्धाः किमवेक्षितुम् क्षमन्ते काहलः कमल मन्दिरे भवत् जङ्घयो श्रियम् अचूचुरद् यतः सम्यते बहु मुख
प्रभञ्जन क्षोभितेन निनदस्ततो मुना तनोति सिन्ध तनये मनोज तूमीर शङ्कां तव देवि जङ्घा तद्बाणभूतम् कमलं तदग्रे पादापदेशेन यदा विरस्ति बृन्देन बृन्दारक सुन्दरीणां नन्देष्ट सूनो सखि वन्दनीये मन्देतरानन्तसु मूलकन्दे वन्दे भवत्या चरणारविन्दे यो यस्य पादौ यदुवर्यभार्ये तस्यैव दृष्टौ गतिदायिनौ तौ चित्रं तदेतत् चरणौ तवेमौ गजेन्द्रयोग्यां दिशतो गतिं नः नलिनायतने मृदु प्रवालम् पदयोस्तावकयोर्लवं प्रतीमः अत एव बिभर्ति पल्लवात् भजते पादत शब्दमस्य पाता पदयोर्द्वितयम् ननु त्वदीयम् भजति स्वामिनि बालमित्ररागम् अथ पल्लवरूपम् अश्नुते तति प्रतिषेधन्ति हि बालसख्यमार्याः यद्वस्तु यद्गुणवतात् कलितानुषङ्गम् तत्तद्गुणीति विदितम् तव पादपद्मे अत्यन्तरागिणि कृतम् हृदयं मुनीनां वैराग्यमेव भजतीति विचित्रमेतत् पादान् सहस्रमपि बालसरोजबन्धोः
Pahadadvayi jayati te. Jagadambadi pya. Bambhi yasamati. Nasad vasuharakanam. Prayo jayah. Kuvalayarti kritam kutasyati navapravalati apikomalante navandate kasht Charanaravindam Shanairanaishit Drishadam Yadamda Sprishan Sashankam Bhagavan Vivahe Shubhataralaksham Adjasushamayatanam Jagatam Janani Shuchidvijaihi Shitamidam Padam Asyamapi Paramiyati Bhida Prathamamakshudayam Vedhata Tvahimarucha Samam Himarucha Charamancha Rame Pradveshtiyaha Padaruchim Tavagriyam Kamindire Drashtumayogyam Ahuhu Drashtumayogyam Antamatra Pratishiddha Drishtim Udyantamadityam Udaharamaha Navarnataha Kevalamipsitartha Dhanadati Tvacharanau Suragau Shriyaiva Nodankita Padmajatau Imau Jagat Pujyatayapi Mataha Ajendra Bhargadi Suravradevite Bhajetava Shiradhije Padambute Vyanati Sattam Yadalakpakam Harehe Purastate Tatra Taratvamuchakaihi Udara Sandeha
मुषं वितन्वति मुदारसं देह धृतां चिदात्मकम् स्वदारविन्देति उदयन्तमिन्दिरे पदारविन्दे हसत श्रिया तदा अपि नीरजस्फुरण हार्यहो रजः स्फुरणापहारि पदयोर्द्वयं तव अपिहं सकप्रणयि धूपहं सकं गमनेन पद्म भवने विशोभते कौचिदङ्घ्रिकमले तव श्रुतौ कंसहिंसक पुरन्ध्रि हंसकौ मञ्जुलैरखिल रञ्जकौरुतैः मानसे विहरतो मधुद्विषः राजक्षोभनखाश्रितम् शुभकरम् राजीव राजी सुहृति पद्मे गाढतमोहरम् तव पदम् बालार्कबिम्बं सतति यद्यप्यम्बसमम् तथापि विदितो भेदस्त्वियानि एतयोः अर्घ्यं संस्कृतम् उत्तरस्य कलयन्ति आद्यस्य पाद्यं बुधाः तव भगवति वन्दे दिव्यपादारविन्दे सदसि यदभिषेकम् शम्भुजं भारि मुख्याः स्वमुकुटघटितस्वः शाखिनिष्पन्नपुष्प प्रसृमरमकरन्दैः अन्वहं तं वतेते प्रणतिषु तव पुण्य द्वन्द्वमासीत् पुरारेः प्रणिपतनत एकम्
लोकमातः त्वदङ्घ्योः चिरविरहकृशस्य स्वावतं सामृतांशोः सर्वनखमयतारा योजनेन द्वितीयम् चरणनलिनयुक्तम् संस्कृतिक्लेशसिन्धोः तव हरिसखि सन्तः तारकम् सङ्गिरन्ते इदमुचितमवेम येन तत्संश्रितानाम् पतिरपि च नखानाम् तारकत्वं दधाति हनिशं प्रकाशम् अधिगन्तुमिच्छया तवधानि सिन्धु तनये पदाम्बुजम् अधिगम्य नूनम् अभवन् यतो नखानि अत एव खञ्च तदभून्नभस्थलम् मरालिकेद्या सुरद्रुमश्रीः अतिविद्रुमश्रीः खरांशुकान्ता नखरां शुकान्तापि अम्बद्वयीयम् तव चित्रमङ्घ्योः चरणाविमौहि करुणानिधेयतः करुणारुणाग्र किरणानुकारिणौ अनुविन्दतस्तपि अरविन्ददं श्रुताम् अपि साधुचक्र बहुमान्यतां भ्रमे तदमाश्रितस्तव अयोधिकन्यके विपदं न जातु भजतीति साम्प्रतम् अपि तत्परागम् अधिमौलिधारयन् अपरागतां व्रजति जन्तुरद्भुतम् श्रितः परागम्
जरथशशाङ्कः दृष्टेन च त्र्यम्बक शीर्षग श्रीः स्पृशन्नपि त्वत्पदयोः परागम् न जातु तारुण्यम् अहो जहाति सुरादिमान्यम् विधुतोपसर्गम् शुभावहं ते मृदुचारुवर्णम् पदं रमेयः प्रणमे जपे द्वा दूरादपास्यति हरमापदं सः पादं त्रपादं तव पङ्कजानां वन्दे भवं देवि करीतु कामः मस्ते समस्तेदपि मञ्जुलाक्षा राजं पराजं वहते यदीयम् पदद्वयं यस्तव देवि सेवते प्रभुश्रितानां द्विपदो भवत्यसौ विधुस्वसत् तत् विमुखस्तु यो नरः चतुष्पदं हन्त वदन्ति तं बुधाः पदयोः सर्वाङ्गराजम् राहुः स्वाभाविकम् वयं त्वेनम् पुष्कलरागप्रियतम हृदयवसच्युपनतम् विजानीमः परमकरावलिरम्या बहुरागधराधरोरु विभ्रमभाक् असिहं सहारिगतिका पतिवत् पितृवत् पितृप्रसूवत् च परमकरावतिरम्या
बहुरागधराधरोर विभ्रम भाक हसिहं सहारि गतिका पतिवत् पितृवत् पितृप्रसूवच्च इति आत्रेय श्री वेंकटाध्वरिकृतिषु श्री लक्ष्मी सहस्रे सौंदर्यस्तबकः अष्टमः संपूर्णः।